ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितेषु शैषिकप्रकरणे भवामः। अस्य शैषिकप्रकरणस्य अस्माकं क्रमे पञ्चमः पाठः चतुर्थः पाठः गतपाठः प्रवृत्तः। अस्मिन् चतुर्थे पाठे वयं सर्वादौ तत्र सूत्रं पठितवन्तः। अव्ययात्यप् इति। अव्ययात् त्यप् इति प्रत्ययः भवति इति। तत्र परिगणनवार्तिकं पठितं, नाम सर्वेभ्यः अव्ययेभ्यः न, तत्र परिगणितानि एव अव्ययानि वर्तन्ते, तेभ्यः एव तत्र त्यपाभाव्यं। तदर्थम् अमेः क्वत्रचिद्रेभ्य एव इति वार्तिकं पठितं। तत्र अमान्तिकसहार्थयोः, नाम अम इति अन्तिकार्थे सहार्थे च उपयुज्यते। अन्तिकं नाम समीपम् इति अर्थं विज्ञाय वयं तत्र उदाहरणानि साधितवन्तः। अमात्यः, इहत्यः, क्वत्यः, ततस्त्यः, तत्रत्यः इत्यादीनि। तत्र परिगणितेषु अव्ययेषु उपरिष्टात् इति अव्ययं नास्ति इति कृत्वा उपरिष्टात् भवः औपरिष्टः इति एव तत्र प्रयोगः अस्माभिः क्रियते। ततश्च तत्र वार्तिकं पठितम्, अव्ययानां भमात्रे टिलोपः इति। तत्र उपरिष्टात् इत्यत्र टेर् लोपः अनेन वार्तिकेन कृतः। तच्च वार्तिकम् अस्माकं श्रुतपूर्वं बहुषु प्रकरणेषु पूर्वं चिन्तितं भवति। अपि च अव्ययानां भमात्रे टिलोपः इति बहिषष्टिलोपविधानात् अनित्यः भवति। अन्यथा तत्रापि अनेनैव स्यात्। तेन आरातीयः, शाश्वतीयः इत्यादि प्रयोगेषु तत्र टेर् लोपो न भवति इति। ततः परम् अस्माभिः वार्तिकं पठितं। त्यब्नेर्ध्रुविति वक्तव्यम् इति। नाम नेः त्यप्रत्ययः ध्रुवार्थे गम्यमाने वक्तव्यः, नित्यः इति प्रयोगः तत्र अस्माभिः साधितः। ततः परं तत्र निसो गते इति वार्तिकं पठितं। नाम निस् इत्यस्मात् गते इत्यस्मिन् अर्थे गते गम्ये शैषिकः त्यप्रत्ययः वक्तव्यः। तत्र षत्वविधायकं सूत्रं ह्रस्वात् तादौ तद्धिते इति पठितम्। आष्टमम् अर्थात् अष्टमाध्यायस्थं। ततः ह्रस्वाद् इणः परस्य सस्यशः स्यात् तादौ तद्धिते इति तस्य सूत्रार्थः दृष्टः। ततः निर्गतः वर्णाश्रमेभ्यः निष्ट्यः सः चण्डालादिः, नाम निष्ट्यः इति प्रयोगः अस्माभिः तत्र साधितः। ततः परं वार्तिकम् अन्यत् पठितम्, अरण्याण्णः इति। अरण्यशब्दात् न प्रत्यये सति आरण्याः, अरण्य इति शब्दात् ण्यप्रत्यये सति आरण्याः इति प्रयोगः साधितः। स्त्रीलिङ्गस्य विशेषणभूतः आरण्याः सुमनसः इति तत्र प्रयोगः दृष्टः। पुनः तत्र दूरादेत्यः इति अन्यः अपि प्रयोगः साधितः, वार्तिकं पठितं। नाम दूरात् इत्यस्मात् एत्येति प्रत्ययः शैषिके अर्थे अस्माभिः पठितः। ततश्च वार्तिकान्तरम् उत्तरादाहञ् इति, नाम उत्तरे भवः, उत्तरस्मिन् भवो वा इत्यस्मिन् अर्थे आहञ् इति प्रत्ययः भवति। औत्तराहः इति रूपं तत्र अस्माभिः साधितम्। किञ्च गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्, उत्तरस्मादागत उत्तरस्मिन् भव इति वार्थः औत्तर इति त्वसाधु। नाम औत्तर इति प्रयोगस्तु असाधुरेव इति पङ्क्तिः पठिता अन्तिमा गतपाठस्य।
व्याख्याने व्याख्यानस्य पङ्क्तिः। इतः अग्रे अस्माभिः अधुना पठनीयं वर्तते। एतावाञ्च विषयः अस्माभिः गते पाठे अर्थात् शैशिकप्रकरणस्य 4थे पाठे पठितः। इदानीं शैशिकप्रकरणस्यास्य 5मस्य पाठस्य तत्र भवति आरम्भः। अतः पञ्चमे अस्मिन् पाठे वयं अग्रिमं सूत्रम् आदाय प्रवर्तामहे। अग्रिमं च सूत्रं भवति तत्र ऐषमो ह्यश्वसोऽन्यतरस्याम् इति। तत्र पदच्छेदः सर्वादौ द्रष्टव्यः। ऐषमो ह्यश्वसः इति एकं पदं वर्तते, पञ्चमी विभक्तेः एकवचनान्तं भवति तद्। ततश्च अन्यतरस्याम् इति विभक्तिप्रतिरूपकम् अव्ययं भवति। तत्र प्रथमस्य पदस्य विग्रहम् एवं कुर्मः। ऐषमश्च ह्यश्च श्वश्च ऐषमो ह्यश्वसः अथवा ऐषमो ह्यश्वः इतरेतरयोगद्वन्द्व क्षन्तव्यः, समाहारद्वन्द्वः वर्तते। तस्मात् ऐषमो ह्यश्वसः इति पञ्चमी विभक्तेः एकवचने भवति। अव्ययात्यप् इत्यस्मात् त्यप् अनुवर्तते। शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमात् वा इति सर्वमपि अत्र लभ्यते। किं कथयति व्याख्याता तत् पश्यामः। एभ्य इति ऐषमस् ह्यस् श्वस् एतेभ्यः इत्यर्थः। एवं किल। तत्र एतेव त्रयः अस्माभिः परिगणिताः इति विग्रहवेलायामपि ज्ञातम्। तत्र रूपाणि पश्यन्तु। मूले तु सूत्रार्थत्वेन एभ्यस्त्यव्वा इत्येव उक्तं, नाम विकल्पेन त्यब् भवति। विकल्पार्थः कुतः आगतः? अन्यतरस्याम् इति शब्दस्य पाठद्वारा आगतः। एवं किल। तर्हि ऐषम ह्यस् श्वस् एते त्रयः शब्दाः वर्तन्ते। एतैः तत्र भवः तत्र जातः इत्यादि शैशिके अर्थे गम्यमाने त्यप् इति प्रत्ययः। तर्हि ऐषमत्य ऐषमत्य सु अं पूर्वरूपम् ऐषमत्यं विशेषणमिदं भवति। ऐषमत्या ऐषमत्यः इत्यपि शक्यते। ततः द्वितीयमपि तत्र रूपं दत्तम् अस्ति, ऐषमस्तनम् इति। तद्विषये अग्रे कथयिष्यति। मूले अग्रे भवन्तः आदौ त्यप् प्रत्ययान्तानि एव रूपाणि पश्यामः। ह्यस् इति अव्ययं वर्तते खलु, गतदिवसाय प्रयुज्यते। तस्मात् त्यपि सति ह्यस्त्यम् इति सिद्ध्यति। श्वस् इति उच्यते, तस्मात् त्यपि सति श्वस्त्यम् इति सिद्ध्यति। नाम ह्यः जातः अथवा ह्यः भवः इत्यस्मिन् अर्थे ह्यस्त्यं श्वः भविष्यति इत्यादि अर्थे तत्र भवः इत्यादि शैशिके अर्थे विवक्षिते त्यप् प्रत्ययः। तत्र कथयति मूले किं व्याख्याता कथयति वक्ष्यमाणौ इति कथयति। पक्षे नैव सत्यं पक्षे वक्ष्यमाणौ ट्युट्युलौ। पक्षे अत्र ट्युप् प्रत्ययः ट्युल् प्रत्ययः च वक्ष्यते इति कथ्यते। नाम अत्र अन्यतरस्यां विकल्पेन खलु उक्तम्। अतः केन सूत्रेण तदग्रे पठ्यते। किं सायञ्जनं ब्राह्णे प्रगेव्यवेभ्यश्ट्युटिलौ तुट्च अनेन सूत्रेण। समीचीनम्।
इत्यनेन इति शेषः नाम अनेन पक्षे वक्ष्यते। तर्हि इदानीं क्रमशः रूपाणि सर्वाणि कथयति। यद्यपि मूले पूर्वमेव प्रदत्तानि सन्ति, परन्तु पक्षे केन प्रत्ययेन भाव्यम् इति आदौ व्याख्याता उपस्थाप्य ततः परम् अधुना उदाहरणानि प्रयच्छन् अस्ति। कथयति ऐषमस् इति अव्ययं वर्तमाने संवत्सरे वर्तते। एवं किल संवत्सरारम्भः भवति खलु चैत्रशुक्लप्रतिपत्तिथेः, सर्वत्र न परन्तु प्रायशः ततः भवति। सर्वत्र अर्थात् तत्तत् सम्प्रदायिनः स्वस्वविशेषदिनादेव संवत्सरारम्भं कुर्मः। ब्रह्मणा निर्मितायाः सृष्टेः आद्यं दिवसं वयं चैत्रशुक्लप्रतिपत्तिथिं मन्यामहे इति कृत्वा तत्र संवत्सरारम्भो भवति इति उच्यते। ततः आरभ्य वर्षात्मकः यः कालः भवति, वर्तमानसंवत्सरस्य यः कालः प्रचलन् भवति, तस्य कृते अव्ययम् उपयुज्यते ऐषमस् इति। ऐषम इति न ऐषमस् इति। अतः ऐषमो ह्यश् इति उक्तं सूत्रे ऐषमो इति तत्र सु इत्यस्य रुत्वं तस्य उत्वं ततः सन्धिं विधाय ओ इति रूपेण तत् श्रूयते ऐषमस्त्यम्। अस्तु, कथयति ततः किं तत्र भवम् इत्यर्थं। तदेव ऐषमस् इति शब्दात्यप्रत्ययः तस्य त्य इति अवशिष्यते। ऐषमस्त्य सु पूर्वरूपम् ऐषमस्त्यम्। ततः अमरकोशस्य उदाहरणं ददाति अस्य अर्थकथनसन्दर्भे। किं कथयति परुत्परार्यैषमो शब्दे परुत्परार्यैषमः अब्दे पूर्वे पूर्वतरे यति इति नाम इत्यमरः अमरकोशे तत्र इत्थम् उक्तम् इति। ऐषमस्तनं तत्र कथयति ट्युट्युलौ वा इति खलु। पक्षे विकल्पेन ट्युप् प्रत्ययः ट्युल् प्रत्ययश्च। ट्युप् प्रत्यये ट्युल् प्रत्यये च प्रत्ययस्य दर्शने च भेदो नास्ति, परन्तु एकत्र लित्करणम् अस्ति, तस्य स्वरे विशेषो भवति इति। लित्स्वरः तत्र प्रवर्तते, स च अस्माभिः स्वरप्रकरणे पठिष्यते। अतः ऐषमस् ट्यु तस्य किम् अवशिष्यते, ट्युलः अपि यु अवशिष्यते, ट्योः अपि यु अवशिष्यते। तस्य तदेव कथयति अग्रे टावितौ टकारः वकारश्च टौ इतौ नाम उभयत्रापि टकारयोः इतसंज्ञा भवति। ट्युलि लकारस्यापि इतसंज्ञा भवति। अतः तत्र उभयत्र टौ इतौ भवतः ट्युलि तु टलौ इतौ भवतः सम्यक्। अतः अयं विवेकः कृतः। टौ इतौ अर्थात् प्रत्ययद्वये अपि ट्यु इत्यत्र ट्युल् इत्यत्रापि च टकारद्वयस्यापि इति संज्ञा भवति, परन्तु ट्युलि तु टलोः इत्थं भवति। अतः टलावितौ इति तत्र वक्तव्यं भवतु। नाम उभयत्र यु इत्येव अवशिष्यते कथञ्चित्। अतः ऐषमस् यु। अग्रे कथयति युवोरनादेशः युवोरनाकौ इति खलु उच्यते। युवोः इति कथितवान्, पश्यन्तु। युवोः अर्थात् उभयत्र यः यु अस्ति, ट्यु इत्यस्य यः यु वर्तते, ट्युल् इत्यस्य च यः युः वर्तते, तयोः द्वयोः अपि युवोः यु इत्यस्य षष्ठीविभक्तेः द्विवचने युवोः इति भवति। यथा गुर्वोः, भानु भान्वोः, तद्वत् युवोः। अनादेशः सम्यक्। ऐषमस् अना तस्य तुट् नाम यः अनादेशः विहितः तस्य तुडागमः भवति। केन? तेनैव सूत्रेण सायञ्चिरं प्राह्णे प्रगेव्यवेभ्यश्ट्युट्युलौ तुट् च इति तत्र उच्यते।
ट्युट्युलौ तुट् च तुडागमोऽपि भवति। अतः तुटः किम् अवशिष्यते? तकारः। तत्र उटावितौ अर्थात् उकारः टकारः च उभयोः संज्ञा भवति, त् इत्येव अवशिष्यते। सः टित्। तर्हि यस्य उक्तः तस्य आद्यवयवत्वेन स्थास्यति। कस्य उक्तः? सः ट्युलः उक्तः अथवा योः ट्युलः ट्योश्च उक्तः। तस्य अनादेशः कृतः अस्माभिः। अतः अन इत्यस्य आदौ आगत्य स्थास्यति, आद्यवयवत्वेन आगत्य स्थास्यति। अतः तत्र स्थितिः भवति ऐषमस् त् अन ऐष्मस्तन। एवं खलु? आम्। तुटौ उकारः उच्चारणार्थः अस्ति इति कथयति। आम्, यदि इति संज्ञायां प्रयोजनं किमपि नास्ति तर्हि तद् उच्चारणार्थमेव ग्राह्यम्। यदि इति संज्ञायां प्रयोजनान्तरं किमपि दृश्यते तर्हि इति संज्ञा ग्राह्या। तत्सर्वं व्याख्यानात्। भवतु नाम कथयति टित्वात् आद्यवयवः तदस्माभिः पठितम्। अतः ऐषमस्त्यम् इति रूपं सिद्धं भवति। अग्रे मूले किमुक्तं? ह्यस्त्यं ह्यस्तनं। यतः ऐषमो ह्यश्वसोऽन्यतरस्याम् इत्यत्र द्वितीयः शब्दः ह्यस् इति अस्ति गतदिवसार्थे। तत्र कथयति अग्रे ह्यस् इति अव्ययं गते अह्नि भवति। गते अह्नि तत्र भवम् इत्यर्थः। ह्यस् इति अव्ययं गते अह्नि। एतदनन्तरम् अर्धविरामः वा स्थापनीयः पुस्तके। भवतां पुस्तके चेत् वरं, मम पुस्तके नास्ति, अतः अहं स्थापयन्नस्मि। तत्र भवं नाम गते अह्नि यज्जातं यद्भवति यत् अभवत् तत् ह्यस्त्यं ह्यस्तनं। ह्यस्त्यम् इति त्यपः पक्षे रूपं तत्र ह्यस्तनम् इति ट्युलोः तुटि च रूपं भवति। यथा अस्माभिः ऐषमस्तनम् इति निर्मितं तद्वत् ह्यस्त्यं ह्यस्तनम् इति रूपद्वयं सिद्धं भवति। अग्रे तृतीयः शब्दः श्वस् इति शब्दः पठितः सूत्रे, ऐषमो इति सूत्रे। तत्र उच्यते श्वस्त्यं श्वस्तनं। तत्र तस्य अर्थं कथयति। श्वस् इति अव्ययम् अनागते अह्नि नाम यद्दिनं नागतं वर्तते, न प्रवृत्तं, नारब्धं वर्तते, तद्दिनाय श्वस्तनम् इत्युच्यते। श्वस् इति अव्ययस्य व्यवहारः वर्तते। एवं खलु? तत्र भवम् इत्यस्मिन् अर्थे प्रत्ययः त्यपः पक्षे श्वस्त्यं ट्योः ट्युलः च पक्षे तुडागमे सति श्वस्तनम् इत्यपि रूपं भवति। एवं खलु? तत्र कथयति ह्यो गते अनागते ह्नीश्वः इत्यमरः नाम कोशकारेण अर्थसङ्कलनम् अत्र विहितं वर्तते। अतः कोशपङ्क्तिं प्रामाण्येन ददाति। ततः पक्ष इति मूले उच्यते पक्षे इति। पक्षे शौवस्तिकम् इति वक्ष्यते। पक्षे शौवस्तिकं श्वसशब्दात् शौवस्तिकम् इति प्रयोगः अपि वक्ष्यते। तत्र सूत्रं स्मारयति व्याख्याता श्वसस्तुट् च कथयति। नाम एतेन सूत्रेण श्वस् इति शब्दात् कथयति इति ठञ् तस्य इकादेशे तुडागमे द्वारादिनाञ्च इति ऐजागमे शौवस्तिकम् इत्यपि वक्ष्यमाणं रूपम् इत्यर्थः। कथम्? अग्रे वक्ष्यते। परन्तु पश्यन्तु कथम् अत्र रूपसिद्धिः भवति। श्वस् इति शब्दः सम्यक् ठञ् प्रत्ययः। श्वस् ठञ् तस्य इकादेशः। श्वस् इक तस्य तुडागमः। श्वस् त इक श्वस्तिक इति एतावदागतं खलु। श्वस्तिक इत्यवस्थायां द्वारादीनाञ्च इति एकम् अग्रे सूत्रं पठिष्यते। तेन ऐजागमः भवति। नाम तत्र वकारः यः अस्ति तस्मात् पूर्वम् आगत्य तत्र औ इति तिष्ठति। अतः श औ व शौ व
स्तिक शौवस्तिक सुप्रत्ययः सस्यऋत्वे विसर्गे सति शौवस्तिकः अथवा विशेषणं यदि नपुंसकलिङ्गे वर्तते तर्हि शौवस्तिकम् इत्यपि रूपं तत्र अस्माभिः वक्तुं शक्यते। तद् अग्रे पठिष्यते, परन्तु अत्र श्वस्त्यं श्वस्तनम् इति रूपद्वयं तु भवत्येव। शौवस्तिकम् इत्यपि तृतीयं रूपं भवति, तद् श्वसस्तुर्च इति सूत्रपठनवेलायां वक्ष्यते ठञः प्रसङ्गे। इति एते सन्ति केचन विशिष्टाः प्रयोगाः अत्र। सम्यक्। ततः अग्रिमम् एतावानेव विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रं वयम् अधुना पठामः। अग्रिमं सूत्रं भवति एवम्। तीररूपोत्तरपदादञ्ञं पदच्छेदः द्रष्टव्यः। तत्र तीररूपोत्तरपदात् इति एकं पदं वर्तते। क्वचित् अत्र तीररूप्योत्तरपदात् इत्यपि पाठः दृश्यते, परन्तु अस्माकं पुरतः तीररूपोत्तरपदात् इत्येवं रीत्या पाठः वर्तते। अतः वयम् एतं रूपोत्तर इति एतादृशं पाठमादाय एव अत्र विचारं कुर्मः। आं, तर्हि कथं विग्रहः? तीररूपोत्तरपदात् इति एकं पदं पञ्चमी विभक्तेः एकवचनान्तं भवति। द्वितीयं पदं वर्तते अञ्ञं, प्रथमाविभक्तेः द्विवचनान्तं च तत्पदं भवति। ततश्च तीरञ्च रूपञ्च तीररूपं तत् उत्तरपदं यस्य तत् तीररूपोत्तरपदम्, एवं तत्र विग्रहः कार्यः। तस्मात् तीररूपोत्तरपदात् इति द्वन्द्वगर्भबहुव्रीहिः भवति। ऐञ्च ञ्च द्वितीयस्य पदस्य विग्रहं वदन्नस्मि। ऐञ्च ञ्च अञ्ञौ, एवं रीत्या तत्र विग्रहः ज्ञेयः। अस्तु, प्रकृते किं कथयति व्याख्याता तत् पश्यामः। तीरोत्तरपदात् रूपोत्तरपदात् क्रमात् ऐञ् नैव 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 ऐञ्यौ इति अस्ति। अतः तत्र मया सम्यक् न पठितं, नाम द्वितीयस्य पदस्य विग्रहः मया सम्यक् न कृतः, तत् सम्यक् कुर्वन्तु। ऐञ्च ञ्य च ञश्च, अयः अवशिष्यते, ञ य इत्यस्य य अवशिष्यते। समीचीनम्। किं कथयति? व्याख्यातारं पश्यन्तु। तीरोत्तरपदात् नाम तादृशं पदं यस्य पदस्य उत्तरपदं तीर इति भवति, अर्थात् समस्तपदम् एव अत्र अपेक्षितम् इति तु स्पष्टतया ज्ञायते। रूपोत्तरपदात् नाम तादृशं पदं यस्य अन्ते रूप इति भवति। अतः रूपोत्तरपदात् क्रमात् नाम यथासङ्ख्यमनुदेशसमानाम् इति परिभाषया यथासङ्ख्यम् अत्र प्रत्ययप्रवृत्तिः भवति। क्रमात् ऐञ् ञ्य इति एतत् प्रत्ययद्वयं भवति। अर्थात् तीरोत्तरपदात् ऐञ् इति प्रत्ययः भविष्यति, रूपोत्तरपदात् च ञ्य इति प्रत्ययः भविष्यति। प्रत्ययद्वयमपि ञित् अस्ति। तत्र उदाह्रियते। मूले किमुच्यते? मूले यथासङ्ख्येन इत्युक्तं, तदेव यथासङ्ख्यमनुदेशसमानाम् इति परिभाषया इत्यर्थः। एवं खलु? तर्हि तत्र उदाह्रियते किं? काकतीरं पाल्वलतीरं शैवरूप्यम्
एवं रीत्या प्रत्ययाः उदाहरणानि उच्यन्ते एवं खलु। तर्हि तत्र काकतीरम् इति तर्हि नाम वाहिकग्रामविशेषः कश्चन वर्तते, तत्र काकतीरे भवम् इति विग्रहः उच्यते। तदेव व्याख्याता कथयन्नस्ति, व्याख्याता ककतीरे भवम् इति कथयति। तत्र पाठभेदः दृश्यते। काकतीरे भवम् इत्यपि तत्र दृश्यते। काकतीरे इति शब्दः च देशवाचकः, नाम वाहिकग्रामवाचकः। वाहिकदेशे कश्चन ग्रामः, तद् ग्रामवाचकः अयं शब्दः काकतीरशब्दः अथवा एषा संज्ञा। तर्हि तत्र भवम् इत्यस्मिन् अर्थे ऐं प्रत्ययः तीररूपोत्तरपदादञ्यौ इत्यनेन सूत्रेण। तर्हि ककतीर अथवा काकतीर इत्यस्मात् ऐं सति काकतीर रेफोत्तरवर्तिनः अकारस्य लोपः काकतीर् काकतीर। अतः काकतीरः एकः विषयः, काकतीरे भवः यः सः अपि काकतीरः। ऐ इति ङित्करणेन स्वरे भेदः भवति, स्वरे विशेषः भवति, तावदेव। यदि तु ककतीर इति मूलप्रातिपदिकम् अत्र स्वीक्रियेत तर्हि तु आदिः यः अच् वर्तते तस्य वृद्धिवर्णः तस्य स्थाने आगत्य स्थास्यति, काकतीर इति भविष्यति इत्यर्थः। सम्यक्। तदिदं प्रातिपदिकं तीरोत्तरपदं भवति, अतः ऐं प्रत्ययः। यथा अत्र पूर्वपदं काक अथवा कक, उत्तरपदं तीर इति भवति इत्यर्थम् इत्यतः। अग्रिमम् उदाहरणं प्रदत्तं पाल्वलतीरम् इति। पल्वलतीरे भवम् इत्यर्थः, एवं खलु। अयमपि वाहिकग्रामविशेषः एकः, कः? पल्वल इति। अद्यत्वे यदि भवन्तः अस्य नाम श्रोतुम् इच्छन्ति साक्षात्, अपि च क्व सः ग्रामविशेषः वर्तते, अथवा अधुना तु महानगरत्वमेव तस्य वर्तते, देहल्यां देहली मुख्य रेलस्थानकात् तत्र 8 वा 10 किलोमीटर् दूरे आग्रामार्गं प्रति यदि आगच्छामः, तत्र एकं नगरं, तस्य नाम पल्वल् इति अस्ति। तत्र तु यद्यपि पूर्वलकारात् परतः अपि अकारः उपयुज्यते हिन्दीभाषया, पलवल इति। यद्यपि संस्कृतोच्चारणं तत्र कर्तव्यं, तर्हि पलवल इति भवेत्, परन्तु हिन्दीभाषया तु पल्वल् इत्येव, अकारः न श्रूयते तत्र, पल्वल इत्येव वदन्ति। परन्तु प्रकृते अतीव साम्यम् अस्ति, एकस्य अकारस्य एव भेदः। पल्वल उच्चारणे तु सोऽपि नास्ति, पल्वल इति। अतः एवमेवं शब्दाः साम्यं भजन्ते अथवा लभ्यन्ते। कदाचित् वाहिकदेशः सः एव उच्यमानः स्यात् वा इति ऐतिह्यं द्रष्टव्यं। तत्र विद्यमानः कश्चन ग्रामविशेषः तत्तीरे भवम्, पल्वलतीरम् नैव, तत्तीरे भवं पाल्वलतीरं। तर्हि पल्वलतीरे भवम् इत्यस्मिन् अर्थे पल्वलतीर इति तीरोत्तरपदात् शब्दात् ऐं प्रत्ययः तीररूपोत्तरपदादञौ इत्यनेन। अतः पल्वलतीर आदिवृद्धिः, पल्वलतीर ऐं आदिवृद्धिः, पाल्वलतीर लकारोत्तरवर्तिनः अकारस्य लोपः, नैव तथा पाल्वल रेफोत्तरवर्तिनः अकारस्य लोपः, पाल्वलतीर् पाल्वलतीर सुअं पूर्वरूपं पाल्वलतीरम् इति भवति तत्र रूपं सिद्धम्। समीचीनं। ततः अग्रिमं रूपं शैवरूप्यम् इति। इदं रूपोत्तरपदत्वं भजते। तत्र कथयति व्याख्याता शिवरूपे भवं शैवरूप्यम् इति। अयमपि वाहिकग्रामविशेषः। कः?
शिवरूपाख्यः। अथ तत्र भवं शैवरूप्यं, तत्र शिवरूप इति शब्दात् कः प्रत्ययः? य इति प्रत्ययः। तस्य किम् अवशिष्यते? य अवशिष्यते, सोऽपि ङित्। अतः तद्धितेषु चामादेः इत्यनेन सूत्रेण आदिवृद्धिः शैवरूप य, पकारोत्तरवर्तिनः अकारस्य लोपः, शैवरूपु य, शैवरूप्य। सु अं पूर्वरूपादिकं विधाय शैवरूप्यम् इति भवति तत्र रूपं सिद्धम्। एवं खलु। अग्रे कथयति, रूप्योत्तरपदेति क्वचित् पाठः, अर्थात् सूत्रस्य तदेव पाठभेदः अस्ति, मया उक्तमासीत् खलु। तद्व्याख्यात्र इदानीं सः विचारः स्पष्टः क्रियमाणः वर्तते। नाम सूत्रस्य तीररूप्योत्तरपदादञौ इत्यपि पाठः दृश्यते। अस्माकं पुरतः कः पाठः वर्तते? तीररूपोत्तर इति पाठः वर्तते। कथयति, तथा सति यदि तथा पाठः वर्तते तर्हि कथयति, तर्हि कस्मात् शब्दात् भविष्यति यप्रत्ययः इति चेत् तीररूप्य इति अस्मात् शब्दात् भविष्यति। तर्हि का स्थितिः? तीररूप्य य इत्यवस्थायां कथयति, यस्येति इकारलोपे द्व्यकाररूपं तीररूप्य य, तीररूप्य इति कथयति। एवं खलु। द्व्यकाररूपं तत्र लप्स्यते। कुतः? हलो यमाम्यमि लोपः इति न प्रवर्तते वा विकल्पेन? हलः परस्य यमः लोपः स्याद्यमि, तर्हि विकल्पेन तस्य लोपः स्यात् खलु। अतः एकयकारयुक्तं रूपमपि द्वियकारयुक्तं रूपमपि लप्स्यते यदि तीररूप्य इति शब्दः मूले पठ्यते तर्हि रूप्यान्तात् एवं रीत्या प्रक्रिया भविष्यति इति कथयति इति। एवं किल। अस्तु, आम्, इदानीम् अग्रे उच्यते। विशिष्टः विचारः तु अधुना अत्र भविष्यति। मूले उच्यते तीररूपान्तात् इति नोक्तम्। नाम तीररूपोत्तरपदात् इत्युक्तं, तीररूपान्तात् इति नोक्तम्। तत्र किं रहस्यम् अस्ति? किमर्थं प्रकृते उत्तरपदग्रहणं कृतम्? उत्तरपदग्रहणस्य किं चारितार्थ्यं, किं प्रयोजनं? चारितार्थ्यं न, किं प्रयोजनं? तीररूप नाम यस्य अन्ते तीर इति अस्ति, यस्य अन्ते रूप इति अस्ति, अथवा पाठभेदेन रूप्य इति यस्य अन्ते वर्तते, तस्मात् ऐ प्रत्ययः अपि च ञ प्रत्ययः भवतु यथासङ्ख्यम्। एवमेव सूत्रं कर्तुं शक्यते किल। तीररूपान्तादञौ लाघवं भवति। कुतः उत्तरपदग्रहणमुच्यते तीररूपोत्तरपदात् इति चेत् तत्र प्रयोजनमस्ति भोः। तत्र मूले उक्तं बहुच पूर्वान् मा भूत् बहुरूपम्। नाम बहुरूप इति रूपान्तादपि तत्र ञ प्रत्ययः न भवतु, तदर्थं तत्र उत्तरपदात् इत्युक्तं, तीररूपोत्तरपदात् इत्युक्तं। तदर्थम् अस्माभिः अधुना आदौ बहुरूप इति शब्दस्य सिद्धिः ज्ञातव्या भवति, ततः परमेव अत्रत्यः विषयः स्पष्टः भवति। व्याख्यातारं पश्यन्तु। विभाषा सुपो बहुच पुरस्तात्तु, एतेन सूत्रेण किम् उच्यते चेत् सुबन्तात्, नाम तत्र सुबन्तं यद्भवति विभाषा सुपः इति, तस्य बहुच इति प्रत्ययः भवति, परन्तु सः प्रत्ययः परतः न भवति, पुरस्तादेव भवति, पुरतः भवति। परश्च इत्यस्य अपवादः भवति अयं। नाम प्रत्ययः इति उच्यते खलु तत्र तृतीयाध्याये, परश्च स च परः परतः एव भवति इति उच्यते। अधिकारद्वयं क्रियते पृथक् पृथक् विशेषेण सूत्रकारेण। प्रत्ययः परश्च, अतः एव अस्माभिः एतावता
कश्चन प्रत्ययः प्रातिपदिकात् अथवा सुबन्तात् पूर्वं कृतो वा? रामशब्दात् सुप्रत्ययः क्रियते। रामशब्दात् परतः एव खलु सः भवति, पूर्वतः तु न भवति खलु। रामसु इत्येव कथयामः, सुराम इति सुप्रत्ययः आदौ भवति वा? न खलु। अथवा एतावता यः कोऽपि तद्धितप्रत्ययः अस्माभिः पठितः सः किं प्रातिपदिकात् पूर्वं विहितो वा? न खलु, परतः एव विहितः। परन्तु अयमेकः अपवादः अस्ति। एतेन यः प्रत्ययः विहितः विधीयते सः प्रातिपदिकस्य आरम्भे भवति, आरम्भे तिष्ठति, परतः न भवति, पूर्वतः भवति। कः अयं प्रत्ययः? बहुच् प्रत्ययः। तदैव उक्तं पुरस्तात् तु, नाम एषः पुरस्तात् भवति, परतः न भवति इति। अतः प्रकृतस्थले परश्च इति अधिकारः न प्रवर्तते। प्रत्ययः परश्च इति उच्यते। इति बहुपूर्वस्य रूपान्तत्वेपि, नाम तर्हि अत्र प्रकृते रूपशब्दस्य पुरस्तात् बहुच प्रत्ययः क्रियते। बहुचः किम् अवशिष्यते? बहु इति। तत्र विशिष्टः अर्थः तत्रापि वर्तते। तमर्थं वयम् अग्रे एव द्रक्ष्यामः, यत्र एतत् सूत्रं वयं पठिष्यामः। एवं खलु। अतः प्रकृते बहुचः बहु इति अवशिष्यते, सः च पूर्वं भवति। तर्हि का स्थितिः जायते? बहु रूपशब्दस्य पूर्वस्मात् इदं तिष्ठति आगत्य। तर्हि बहु रूप इति जायते। तर्हि तत्र कथयति अग्रे, इति बहुपूर्वस्य रूपान्तत्वेपि, नाम रूपान्तत्वम् अत्र वर्तते। कथयति तदुत्तरपदत्वाभावात् न ञ इति भावः। रूपान्तत्वम् अस्य वर्तते बहुरूप इति शब्दस्य, परन्तु उत्तरपदत्वं न वर्तते। कस्य? रूपशब्दस्य। कुतः? यतः अत्र कयोश्चिद्वयोः पदयोः मध्ये, यथा शिवरूप इति प्रयोगे आसीत् खलु, समासः न जातः वर्तते। समासः यदि न जातः वर्तते तर्हि उत्तरपदं यद्वर्तते तत्पदं नाम अत्र अन्ते यः दृश्यते रूप इति शब्दः, सः शब्दः उत्तरपदत्वं न भजते। अत्र पूर्वं यः श्रूयते बहु इति, तत् न पदं, सः तु प्रत्ययः। एवं खलु। यदि बहु इति पदमपि भवति, शब्दरूपमपि अस्ति, तद्भिन्नं, तन्नास्ति अत्र। अत्र तु बहुचि इति प्रत्ययः वर्तते। एवं खलु। यथा वदामः खलु, अहं तु बहुभोजनं खादामि, तत्र प्रातिपदिकमेव तत् सुबन्तमेव, तत् नपुंसकलिङ्गे, अपि च विशेषनिघ्नं तत्। बहु नपुंसकलिङ्गे, बहुः पुल्लिङ्गे, बह्वी स्त्रीलिङ्गे। सः बहुशब्दः अत्र न चर्च्यते, अत्र तु प्रत्ययः चर्च्यते, बहुच इति। अतः यः बहु इति वर्तते सः प्रकृते प्रत्ययः वर्तते। अतः तस्य अन्ते यः श्रूयते रूप, सः तस्य अन्ते अस्ति सत्यं, परन्तु उत्तरपदत्वेन नास्ति सः तत्र। अतः प्रकृते यदि सूत्रं तीररूपोत्तरपदात् इति अनुक्त्वा तीररूपान्तात् इति यदि उच्येत, तर्हि बहुरूप इति शब्दः बहुरूप इति शब्दः रूपान्तः अस्ति एव खलु। रूपान्ते सति अत्रापि ञप्रत्ययः स्यात्। ञ इति प्रत्ययः यदि अत्र स्यात् तर्हि बाहुरूप्यम् इति अनिष्टं रूपं लप्स्यते। रूपं किमपेक्षितं? बाहुरूपं। बाहुरूप्यम् इति अनिष्टं, बाहुरूपम् इत्येव इष्टम्। एवं खलु। अतः तत्र बहुरूपशब्दात् अण् औत्सर्गिकः शेषे इत्यनेन आदिवृद्ध्यादिकं विधाय बाहुरूप सुअं बाहुरूपम् इत्येव लभ्यते। तदेव मूले उक्तं किं? बहुच पूर्वान् मा भूत् इति। एवं खलु। अतः अतीव विचिन्त्य सूत्रकारेण सूक्ष्मेक्षिकया तत्र इदम् उक्तम्।
समीचीनं मन्ये एषः विषयः भवतां स्पष्टः स्यात्। एवं प्रत्युदाहरणैः सूत्राणाम् इतोपि दृढतया अवगमनं भवति, तत्र तु नास्ति संशयः। अस्तु, एतत् सूत्रगतः एतावान् विशेषः अत्र सम्पन्नः। अधुना वयम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति एवं: दिक्पूर्वपदादसंज्ञाया ञः। तत्र प्रथमं पदं वर्तते दिक्पूर्वपदात् इति, पञ्चमी विभक्तेः एकवचनान्तं तत्। असंज्ञायाम् इति सप्तमी विभक्तेः एकवचनान्तम्। समीचीनं। तत्र दिक्पूर्वपदं यस्य तद्दिक्पूर्वपदं तस्मात् दिक्पूर्वपदात् बहुव्रीहिसमासो भवति। न संज्ञा असंज्ञा तस्याम् असंज्ञायाम् इति सप्तमी विभक्तेः एकवचनं भवति। समीचीनम्। ततः किं कथयति व्याख्याता, अथवा ततः पूर्वं किं किम् अत्र अनुवर्तते तदपि द्रष्टव्यं। शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च स्मर्थानां प्रथमाद्वा इति सर्वं लभ्यते। दिक्पूर्वपदात् इत्यत्र व्याख्याता कथयति पञ्चम्यर्थे सप्तमी। किं भोः दिक्पूर्वपदात् इति। आमामामाम् दिक्पूर्वपदात् इति पदस्य विषयः न उच्यते। संज्ञायाम् असंज्ञायाम् इति या सप्तमी प्रयुक्ता तस्याः सप्तम्याः विषये एषः कथयन्नस्ति। किं पञ्चम्यर्थे सप्तमी नाम असंज्ञायाम् इत्यत्र पञ्चम्यर्थे सप्तमी प्रयुक्ता वर्तते। वस्तुतः पञ्चम्याः एव अर्थः तत्र वर्तते इति व्याख्याता कथयति। पञ्चम्यर्थे सप्तमीमादाय तर्हि सूत्रार्थम् इत्थं करोति। कथं पश्यन्तु। असंज्ञाभूतात् अतः एतादृशः अर्थः आगच्छति इति कथयति। पञ्चम्यर्थे सप्तमी विधानञ्च व्यत्ययेन तदस्माभिः पूर्वं श्रुतं वर्तते। पठनीयं तु अग्रे वर्तते, परन्तु श्रुतं पूर्वं वर्तते, एवं खलु। अतः किमुच्यते? असंज्ञाभूतात् दिक्पूर्वपदकात् ञः स्यादित्यर्थः। ञप्रत्ययः भवति इति तस्य अर्थः। समीचीनं। तर्हि उदाह्रियते। प्रयोगः यः अग्रे उदाह्रियमाणः वर्तते सः श्रुतपूर्वः भवतां साधितपूर्वः च वर्तते। अस्तु, मूले किं कथयति? अणोपवादः नाम अणः अयम् अपवादः वर्तते। अणप्रत्ययः शैशिकः प्राप्तः भवति, तस्य अयम् अपवादो भवति, एवं खलु। तर्हि अग्रे प्रयोगः अत्र साधनीयः वर्तते। पौर्वशालः शैशिकः अण नाम अयमपि शैशिकः एव अस्ति। ञ इति प्रत्ययः। अण यः मया पूर्वमुक्तः शैशिकः सः औत्सर्गिकः इति वक्तव्यं। प्राग्दीव्यतोण् इति नियमितत्वात् अथवा अधिकृतत्वात्। अस्तु, तर्हि पौरुषाल इति रूपं साधनीयं। कथं सेत्स्यति इति चेत् तत्र उच्यते पूर्वस्यां शालायां भवित्यर्थे तद्धितार्थोत्तरपदसमाहारे च इति समासात् ञः पूर्वं सिद्धिः कृता अस्ति अस्माभिः समासेषु विस्तरेण वयं जानीमः। अतः पूर्वस्यां शालायाम् इति लौकिकविग्रहः। अलौकिकविग्रहः पूर्वङि शाला पूर्वाङि शाला पूर्वाशाला। सम्यक्। सर्वनाम्नः वृत्तिमात्रपुंवद्भावः इति खलु उच्यते। तेन पुंवद्भावः अत्र पूर्वा इति पूर्व इति रूपेण लभ्यते। अतः पूर्वशाला इति लभ्यते। तद्धितप्रत्ययः कः? ञप्रत्ययः। आदिवृद्धिः पौर्वशाला ञ इत्यस्य कः अवशिष्यते? पौर्वशाला पौर्वशाला इत्यत्र लकारोत्तरप्रत्ययः आकारः, तस्य लोपः। पौर्वशाल पौर्वशाल सुप्रत्ययः सस्य ऋत्वविसर्गे सति पौर्वशालः इति भवति प्रयोगः सिद्धः। सम्यक्।
ततः मूले अन्यदपि किमपि उक्तं वर्तते। असंज्ञायां किम् इति कथयति। संज्ञाभूतायाः प्रकृतेः मा भूत् इति। पौरुषाल इत्यत्र दिक्पूर्वपदत्वमस्ति एव किल। दिग्वाचकः शब्दः पूर्वपदत्वेन कः प्रयुक्तः? पूर्व इति शब्दः। अतः पौरुषालः इति सिद्धः। परन्तु संज्ञा नास्ति सा। कश्चन अस्ति यः पूर्वस्यां शालायां जातः भवति वा भवः वा, सः पौरुषालः। परन्तु संज्ञावाचकादेव तत् क्षन्तव्यः, असंज्ञाभूतादेव तत्। असंज्ञाभूतः यः वर्तते ततः तु न। अतएव कथयति संज्ञाभूतायाः प्रकृतेः मा भूत्। संज्ञाभूता यदि प्रकृतिः तत्र अस्ति, तत्र प्रत्युदाहरति किं? पूर्वेषु कामशम्यां भवः, पूर्वैषु कामशमः। एवं खलु। तत्र पूर्वपदं किं? पूर्व, तच्च दिग्वाचकम्। उत्तरपदं किम्? इषुकामशमी इति खलु। पूर्वेषु कामशमी इति काचित् संज्ञा, कस्यचित् ग्रामस्य संज्ञा अस्ति। इदञ्चोदाहरणं दिक्सङ्ख्यसंज्ञायाम् इति सूत्रपठनवेलायाम् अस्माभिः उदाहृतं, तत्र साधितं किं? पूर्वेषु कामशमी इति कर्मधारयः तत्र अनुमन्यते संज्ञायां गम्यमानायाम् एव। अतः पूर्वेषु कामशमी इति या एषा प्रक्रिया, इति या एषा प्रकृतिः, सा तत्र संज्ञाप्रकृतिः वर्तते, संज्ञाभूता प्रकृतिः वर्तते। कुतः? कस्यचित् ग्रामस्य नाम तत्, अतः संज्ञा। अतः तस्यां भवः यः, सः तु पूर्वैषु कामशमः। तत्र ञ इति प्रत्ययः न भवति, परन्तु अण इत्येव भवति। यद्यपि ञ इति प्रत्यये सत्यपि पूर्वैषु कामशमः इति सिद्ध्यति, परन्तु स्वरे भेदः। ञित्स्वरः अत्र नापेक्षितः, अत्र णित्स्वर एव अपेक्षितः। अतः औत्सर्गिकेन अणा एव अत्र भूयते। एवं खलु। तत्र पूर्वेषु कामशमीति खलु संज्ञा। तर्हि पूर्वैषु कामशमः इति कथं? नाम उत्तरपदस्य आदिवृद्धिः कथम्? एवं किल। अपि च पूर्वपदस्य आदिवृद्धिः कुतो न? एवं खलु। वा न वा? तत्र अणप्रत्ययः अत्र विधीयते, एवं खलु, औत्सर्गिकः। तर्हि औत्सर्गिके अणि सति तत्र आदिवृद्धिः कुतो न? पौर्वेषु कामशमीति कुतः न? इषु कामशमी इत्यस्य यः इकारः अस्ति तस्य वृद्धिः कुतः श्रूयते? पौर्वैषु कामशमीति कुतः श्रूयते इति चेत् तत्र उच्यते प्राचां ग्रामनगराणाम्। एवं खलु। इति अग्रे सूत्रं पठिष्यते। तेन सूत्रेण कथ्यते इति उत्तरपदवृद्धिः इति। नाम प्राचां ग्रामनगराणाम् इत्यनेन सूत्रेण उत्तरपदम् इषु कामशमी इत्यत्र उत्तरपदं किम् अस्ति? पूर्वेषु कामशमी इत्यत्र उत्तरपदं किम् अस्ति इति चेत् इषु कामशमी इति उत्तरपदं तत्र वर्तते। अतः तस्य इकारस्य वृद्धिः भवति, पूर्वपदवृद्धिस्तु अत्र न भवति। उत्तरपदस्यैव वृद्धिः एतेन भवति। एषा च उत्तरपदवृद्धिः अस्माभिस्तावत् अग्रे पठिष्यते। सम्यक्। अतः पौर्वैषु कामशमी अथवा पौर्वेषु कामशमी इति वा न भवति, प्रयोगः कः भवति? पूर्वैषु कामशमी, क्षन्तव्यः, पूर्वैषु कामशमः इत्येव प्रयोगः भवति। तद्धितप्रत्यये परतः, तत्रापि अण यदा परतः भवति, शैषिकः। आम्, या तु केवला संज्ञा अस्ति, अर्थात् मूलशब्दः वर्तते, तत्र तु वृद्धिप्रसङ्गः एव नास्ति। तत्र तु पूर्वेषु कामशमी इत्येव नाम वर्तते। सम्यक्। अतः संज्ञावाचकः अयं शब्दः, अतः ज्ञान अपि तु औत्सर्गिकः अणेव।
वृद्धिविधानमपि अग्रे पठिष्यमाणं यद् वर्तते तदत्र उक्तम् इत्युत्तरपदवृद्धिः इति एतावान् विशेषः एतत् सूत्रगतः भवति। समीचीनं। ततः अग्रे अग्रिमं सूत्रम् अधुना वयं प्रविशामः। तच्च सूत्रं भवति इत्थम्। मद्रेभ्यो इति। तत्र प्रथमं पदं भवति मद्रेभ्यः। पञ्चमी विभक्तेः एकवचनम् अस्ति। ऐ ऐ इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनम् अस्ति। सम्यक्। ततः प्रकृते दिक्पूर्वपदात् संज्ञायाम्यः इत्यस्मात् सूत्रात् दिक्पूर्वपदात् इत्यनुवर्तते। ततः शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति सर्वं लभ्यते। एवं किल। तर्हि तत्र कः अर्थः? इत्येवेति। व्याख्याता किं कथयति? इत्येवेति। किमुक्तं मूले? तद्द्रष्टव्यं। दिक्पूर्वपदात् इत्येव। नाम दिक्पूर्वपदात् मद्रशब्दात् ऐ इत्यर्थः इति। एवं किल। अतः तत्र दिक्पूर्वपदात् यः मद्रशब्दः वर्तते तस्मात् ऐ इति प्रत्ययः भवति। अपि च अस्तु, तत्र उदाह्रियते, उदाहरणं प्रस्तूयते। किम् उदाहरणं तु अस्माभिः पौर्वमद्रः आपरमद्रः इति साधनीयं वर्तते। अस्तु, व्याख्याता किं कथयति अग्रे पश्यामः। पर्युदासादिति। मूले उक्तं किमुक्तं? दिशो मद्राणाम् इति। मद्रपर्युदासात् आदिवृद्धिः इति। नाम दिशो मद्राणाम् इत्यनेन उत्तरपदवृद्धिः खलु क्रियते। तदेव अग्रे उच्यते। उत्तरपदवृद्धेः पर्युदासे सति आदिवृद्धिः इत्यर्थः इति। एवं खलु। अतः तत्र प्रयोगः साध्यते। किं? पौर्वमद्रः आपरमद्रः। तर्हि पूर्वमद्रे भवः। पूर्वमद्रशब्दः मद्रान्तः। एवं खलु। तस्य च स च मद्रशब्दः दिक्पूर्वपदः वर्तते। तस्मात् पूर्वं पूर्वशब्दः दिग्वाचकः वर्तते। अतः दिक्पूर्वपदत्वम् अस्य मद्रशब्दस्य वर्तते। अतः पूर्वमद्र इति शब्दात् ऐ इति प्रत्ययः। आदिवृद्धिः पौर्वमद्र सु सस्य ऋत्वविसर्गे सति पौर्वमद्रः इति रूपं सिद्ध्यति। एवमेव आपरमद्रः, अपरशब्दः अपि दिग्वाचकः खलु। अतः आपरमद्र इत्यत्रापि मूलशब्दः यः कः अपरमद्र, तस्यापि दिक्पूर्वपदत्वं वर्तते। अतः अपरमद्रशब्दादपि ऐ सति आदिवृद्धौ अकारलोपे आपरमद्र सुप्रत्ययः सस्य ऋत्वविसर्गे सति आपरमद्रः इति रूपं भवति तत्र सिद्धम्। एवं खलु। अतः एवं रीत्या अत्र कर्तव्यः विवेकः। तदेव मध्ये यदुक्तं तस्य स्पष्टता कर्तव्या। किं नाम दिशो मद्राणाम् इति मद्रपर्युदासात् आदिवृद्धिः इति। नाम दिशो मद्राणाम् इत्यनेन नाम तत्र उच्यते दिग्वाचकाः ये शब्दाः वर्तन्ते ततः परतः नाम दिक्पूर्वपदाः ये वर्तन्ते शब्दाः तेषाम् उत्तरपदवृद्धिः भवति, परन्तु अमद्राणां मद्रभिन्नानामेव, न तु मद्रशब्दस्यापि इति। अतः प्रकृते प्रकृते उत्तरपदवृद्धिः न भवति, पूर्वपदवृद्धिरेव भवति। तदेव अतः कथयति मूले इति मद्रपर्युदासाद् आदिवृद्धिः। नाम उत्तरपदवृद्धौ मद्रशब्दः यदि पदत्वेन वर्तते तर्हि तस्य उत्तरपदस्य आदिवृद्धिः न भवति, अपि तु
समग्रस्य पदस्य पूर्वपदं यद् वर्तते तस्य पूर्वपदस्य एव आदिवृद्धिः भवति। अतः पौर्वमद्रः आपरमद्रः इत्युच्यते। यदि अयं प्रतिषेधः न स्यात् दिशो मद्राणाम् इत्यत्र अमद्राणाम् इति, तर्हि तु पूर्वमाद्रः अपरमाद्रः इत्यादीनि अनिष्टानि रूपाणि भवन्ति स्म इत्यर्थः। पर्युदासो नाम निषेधः। एवं खलु। अग्रे कथयति पौर्वमद्र इति पूर्वेषु मद्रेषु भवेत्यर्थः। तदेव तत्र तद्धितार्थोत्तरपदसमाहारे चैत्यनेन समासः पूर्वमद्र यथा पौर्वशालः इति साधितं खलु, तद्वत् पौर्वमद्रः आपरभद्रः इति अत्र प्रयोगाः साधनीयाः। समीचीनम् इति अयं कश्चन विशेषः अस्मिन् सूत्रे। परन्तु तत्र पूर्वमेका पङ्क्तिः व्याख्यात्रा उक्ता, तां पङ्क्तिमपि पश्यामः। किम् उक्तं? बहुवचनात् जनपदवाचिन एव ग्रहणं मद्रेभ्यः इत्युक्तं। कुतः बहुवचनं कुतः उक्तं? जनपदवाचिनः एव ग्रहणं यथा स्यात् तदर्थम्। एवं खलु। नाम मद्रः कश्चन देशविशेषः, तस्मिन् देशे बहूनि जनपदानि बहवः जनपदाः वर्तन्ते। अतः ते सर्वेपि मद्रपदवाच्याः, मद्राः ते सन्ति। एवं खलु। तस्य च बहुत्वे लुक् भवति, तदस्माभिः तद्राजप्रकरणे पठितं किल। अतः मद्राः नाम तदेव मद्रजनपदाः इति। जनपदशब्दात् क्षत्रिया दै इति खलु कथयामः। तत्र च अयः लुक् भवति बहुवचने गम्यमाने। एवं किल। अतः प्रकृते बहुवचनत्वेन एवं ज्ञायते यत् अत्र मद्रदेशः न मद्रजनपदः ग्राह्यः इति अर्थः। सम्यक्। तर्हि अयमपि विषयः स्पष्टः जातः इति एतावान् विशेषः एतत् सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं भवति उदीच्य ग्रामाच्च बह्वचोऽन्तोदात्तात् इति। सूत्रस्य पदच्छेदः तत्र उदीच्य ग्रामात् पञ्चमी विभक्तेः एकवचनं भवति। उदीच्यश्चासौ ग्रामश्च उदीच्य ग्रामः, अथवा उदीचि भवः उदीच्यः, उदीच्यश्चासौ ग्रामश्च उदीच्य ग्रामः, तस्मात् उदीच्य ग्रामात्। बह्वचः बहवः अच् यस्य अथवा यस्मिन् सः बह्वच, तस्मात् बह्वचः उदीच्य ग्रामात् इत्यस्य विशेषणं तत्। अन्तोदात्तात् अन्तः उदात्तः यस्य सः अन्तोदात्तः, तस्मात् अन्तोदात्तात्। एवं रीत्या तत्र विग्रहः कर्तव्यः। एवं किल। तर्हि अयं सूत्रे विद्यमानानां पदानां विग्रहः। आम् उदीच्य ग्रामाच्च बह्वचोऽन्तोदात्तात्, आम् एतावदेव सूत्रं। तत्र किं किम् अनुवर्तते तद् द्रष्टव्यं। तत्र कथयति नैव अनुवृत्तिः तत्र नाम सत्यं मूलेपि कथयति किं स्यात्, किं कथयति ऐं स्यात्, नाम ऐं इति प्रत्ययो भवति। नाम मद्रेभ्योऽञ् इत्यस्मात् ऐं इति अनुवर्तते। ततः शेषे तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एते सर्वेपि अत्र अनुवर्तन्ते। सम्यक्। अतः सूत्रार्थः तर्हि कः स्यात् इति चेत्, नाम मूले तु शेषपूरणेनैव सूत्रार्थः कृतः, परन्तु एवं सूत्रार्थः ज्ञातव्यः पूर्णतया। अन्तोदात्तात् तत्र बह्वच उदीच्य ग्रामात्
उदीच्यग्रामवाचकः शब्दः स्यात् सः बहवत् स्यात् अन्तोदात्तः अपि स्यात् तादृशात् सुबन्तात् अथवा प्रातिपदिकात् शैषिकः ऐं प्रत्ययः भवति इति सूत्रस्य अर्थः। अस्मिन् पाठे अस्माभिः ज्ञातः। अग्रिमे पाठे अस्य उदाहरणानि द्रक्ष्यामः। अत्रैव मङ्गलं भवति। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु शैषिकप्रकरणस्यास्य अस्माकं क्रमे पञ्चमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।